तृतीय स्कंध अथ चतुर्दशोध्यायशुक उवाच निशम्यकसारणोपवर्णिता हरे कथा कारणसुकत्म पुनः सपाप्रच्छतमुद्यताञ्जलिर्न चातितृप्तो विदुरोधृतव्रतः विदुर उवाच तेनैव तु मुनिश्रेष्ठ यज्ञमूर्तिना आदिदैत्यो हिरण्याक्षो हत इत्यनुशुश्रुम तस्य चोद्धरतः क्षोणीं स्वतंष्ट्राग्रेण लीलया दैत्यराजस्य च ब्रह्मन् कस्माद्धेतोरभून्मृधः मैत्रेय उवाच साधु वीरत्वया पृष्ठ म अवतार कथां हरे यत् त्वं पृच्छसि मर्त्यानां मृत्युपाश विसातनीं ययोत्तान पदह पुत्रो मुनिना गीतयार भकः मृत्युः कृत्वाइव मूर्ध्नं मारुरोह हरेः पदाम् अथात्रापीतिहासोऽयं श्रुतो मे वर्णितः पुरा ब्रह्मणा देवदेवेन देवानामनुपृच्छतां दितिर्दाक्षायणीक्षत्तर्मारीचं कस्य पंपतिम् अपत्यका संध्यायादिता इष्वाग्निजिहु पयसा पुरुषम यजुषा पति निम्लोच्यर्क आसीन मग्नगारे सीतिवाच एष मां त्वत्कृते विद्वन् कामात्तसरासनः दुनोतिदीनां विक्रम्य रम्भामिव मतङ्गजः तद्भवान् दह्यमानायां सपत्नीनां समृद्धिभिः प्रजावती नाम भद्रम ते मय्यायुंता हम भरतरियाम लोकानाविशते यसा पतिर्भविधोया साजया नुजातेरा पिता नो भगवान् दक्षो दुहित्रिवत्सलः कं वृणीतवरं वत्स इत्यपृच्छत नः पृथक् स विदित्वात्मजानां भावं सन्तानभावनः त्रयोदशाददात्तासाम् या शीलमनुव्रता अथ मे कु कल्याण कामं कंज विलोचन आर्तोपर्पणम भूमन नमोघमीयसी तं वीरमीच कृपा बहुभाषिणी प्रत्याहानुनयन वाचा प्रवृद्धानंगकस्मलाम एसते हम विधास्यामि प्रियं भीरु यदिच्छसि तस्याह कामं न कह कुर्यात् सिद्धिस्त्रैवर्गिकीयतः सर्वाश्रमानुपादाय स्वाश्रमेण कलत्रवान् व्यसनार्णवमत्येति जलया नैर्यथार्णवम् यामाहुरात्मनो ह्यर्धं श्रेयस्कामस्य यस्यां स्वधुरमध्यस्य पुमाश्चरति विज्वरः या दुर्जया नितराश्रमैः वयं जये महिलाभिर्दस्यून् दुर्गपतिर्यथा न वयं प्रभवस्तां त्वा मानु कर तुम गृहेश्वरी अप्यायुसा वा कार्सनेना ये चाने गुणग्रध नवाह अथापिकाम मेतम ते प्रजात्यै यथा मामनाति वो चांती मुहूर्तं प्रतिपालय एषा वेला, घोराणां घोरदर्शना चरन्ति अस्यां भूतानि भूतेशानुचराणि हा एतस्यां साध्विसन्ध्यायां भगवान् भूतभावनः परीतो भूतपर्षद्भिर्भृषेणाटतिभूतराट् श्मशानचक्रानिलधूलिधूम्र विकीर्णविद्योतजटा कलापः भस्मा देवा स्त्रिभिः पास्यति देवरस्ति न यस्य लोके स्वजनः परो वा नात्यादितो नोत कश्चिद्विगर्हः वयं मासा स्महेजाम्बतभुक्तभोगाम् यस्या नवद्याचरितं मनीषिणो मनीषिनो बिभित्सवः निरस्तशाम्यातिशयोऽपि यत् स्वयम् पिशाचर्यामचरद्गतिः सताम् हसन्ति यस्या चरितं हि दुर्भगाः विदुषः समीहितं यैर्वस्त्रमाल्या स्वभोजनं स्वात्मतयो पलालितम् ब्रह्मादयो यत्कृतसेतुपाला यत्कारणं विश्वमिदं च माया आज्ञा करीतास्य चर्या अहो विभूम्नाश्चरितं विडम्बनम् मैत्रेय उवाच सैवं संविदिते भर्त्रा मन्मथोन्मथितेन्द्रिया जग्राहवासो ब्रह्मर्षेर्भृषलीव गतत्रपा सविदित्वाथ भार्यायास् तं निर्बन्धं विकर्मणि नत्वादिष्टाय रहसि तयाथोपविवेशः अथोपस्पृश्य सलिलं ध्यायञ्जजापविरजं ब्रह्मज्योतिः सनातनं दितिस्तु व्रीडिता तेन कर्मावद्येन भारत मधो मधोमुख्यभ्यभासत दितिरुवाच मामे गर्भमि मम ब्रह्मण भूतानाम ऋषभोवधी रुद्रः पतिर्हि भूतानाम यस्या करवमहसं नमो रुद्राय महते देवा मेढुसे शिवाय न्यस्तदण्डाय धृतदण्डाय मन्यवेश नः प्रसीदतां भामो भगवानुर्वनुग्रहः व्याधस्याप्यनुकम्प्यानां स्त्रीणां देवः सतीपतिः मैत्रेय उवाच स्वसर्गस्यासि संलोक्या मासानां प्रवेपतीं निवृत्तसन्ध्यानियमो भार्यामाहप्रजापतिः कश्यप उवाच अप्रायत् त्त्मनस्ते मन मदेचारेण देवाति भविष्यस्तवा भद्रा भविष्यतस्तवा भद्रा वभद्रे जाठराधमौ लोकान्सपालां स्त्रीश्चण्डी मुहुराक्रन्दयिष्यतः प्राणिनां हन्यमानानां दीनानामकृतागसां स्त्रीणां निगृह्यमाणानां कोऽपि तेषु महात्मसु तदा विश्वेश्वरः क्रुद्धो भगवान् लोकभावनः हनिस्यत्यवतीर्यासौ यथाद्रिन सतपर्वधृ देतिरुवाच वधम भगवता साक्षात् सुनाभोदार बाहुना आशासे पुत्रयोर्महियम मा क्रुद्धा ब्राह्मणा विभो न ब्रह्मदंडदग्धस्य न भूतभयदस्य च यां यां योनिमसौ गतः कश्य उवाच कृतशोकानुतापेन सद्यः प्रत्यवमर्शनात् भगवत्युरुमानाच्च मय्यपि चादरात् पुत्रस्यैव तु पुत्र पुत्राणां भवितैकः सतां मतः गास्यन्ति यद् यशः शुद्धं भगवद् यशसा योगैर्हेमेव दुर्वर्णं भावयिष्यन्ति साधवः निर्वैरादिभिरात्मानं यच्छीलमनुवर्तितुं यत्प्रसादादिदं विश्वं प्रसीदति यदात्मकं शस्वदृग्भगवान् यस्य तोष्यते नन्ययादृशा स महाभागवतो महाभागवत महात्मा महानुभाव महता महिष्ठ प्रवृद्धिया ह्युभासै निवेश विहास्यति अलं पटः शीलधरो गुणाकरो हृष्टः परर्ध्या व्यथितो दुःखितेषु अभूतशत्रुर्जगतः शोकहर्ता नैदाघिकं तापमिवो डुराजः अन्तर्बहिश्चामलमाब्जनेत्रं स्वपूरुषेच्छानुगृहीतरूपम् पौत्रास्तव श्रीलनाललामम् द्रष्टा स्फुरत्कुण्डलमण्डिताननम् मैत्रेय उवाच श्रुत्वा भागवतं पौत्र ममोदतदितिर्भृशाम् पुत्रयोश्च वधं कृष्णात् विदित्वासीन्महामनाः ॐ जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे द्वितिकश्यपसंवादे चतुर्दशोऽध्यायः श्रीकृष्णार्पणमस्तु